हरि ओं व्यङ्कटेशो वासुदेव प्रद्युम्नोऽमितविक्रमः सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेव स्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महार्भत्ता मधुरः पुरुषोत्तमः चोलपुत्र प्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृद भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्द गोविन्द विष्णुर्वैकटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतिदं कीर्तितं यस्य विष्णोरमिततेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठेत् घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनलान् लभेत् रोगार्ते मुच्यते रोगात् बद्धो मुच्यत बन्धनात् यद यदिष्टतमं लोके तत्तत् प्राप्तोऽत्र संशय ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नूनां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चनः वेङ्कटेशसमो देवो न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीवेङ्कटगिरिमहात्म्ये श्रीवेङ्कटेशस्तोत्रं सम्पूर्णम्। हरि ओं व्यङ्कटेशो वासुदेव प्रद्युम्नोऽमितविक्रमः सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेव स्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महार्भत्ता मधुरः पुरुषोत्तमः चोलपुत्र प्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृद भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्द गोविन्द विष्णुर्वैकटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतिदं कीर्तितं यस्य विष्णोरमिततेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठेत् घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनलान् लभेत् रोगार्ते मुच्यते रोगात् बद्धो मुच्यत बन्धनात् यद यदिष्टतमं लोके तत्तत् प्राप्तोऽत्र संशय ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नूनां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चनः वेङ्कटेशसमो देवो न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीवेङ्कटगिरिमहात्म्ये श्रीवेङ्कटेशस्तोत्रं सम्पूर्णम्। हरि ओं
व्यङ्कटेशो वासुदेव प्रद्युम्नोमितविक्रमः सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महार्भत्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृतभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्द गोविन्द विष्णुर्वैकटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतिदं कीर्तितं यस्य विष्णोरमिततेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठेद् घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनलान् लभेत् रोगार्ते मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यद यदिष्टतमं लोके तत्तत् प्राप्तोऽत संशय ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नूनां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः व्यङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चनः व्यङ्कटेशसमो देवो न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीवेङ्कटगिरिमहात्म्ये श्रीवेङ्कटेशस्तोत्रं सम्पूर्णम्। हरि ओम्। व्यङ्कटेशो वासुदेव प्रद्युम्नोमितविक्रमः सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महार्भत्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृतभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्द गोविन्द विष्णुर्वैकटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतिदं कीर्तितं यस्य विष्णोरमिततेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठेद् घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनलान् लभेत् रोगार्ते मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यद यदिष्टतमं लोके तत्तत् प्राप्तोऽत संशय ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नूनां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः व्यङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चनः व्यङ्कटेशसमो देवो न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीवेङ्कटगिरिमहात्म्ये श्रीवेङ्कटेशस्तोत्रं सम्पूर्णम्। हरि ओम्।
व्यङ्कटेशो वासुदेव प्रद्युम्नोमितविक्रमः सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेव स्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महार्भक्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृद भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्द गोविन्द विष्णुर्वैकटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतिदं कीर्तितं यस्य विष्णोरमिततेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठेत् घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनलान् लभेत् रोगार्ते मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यद यदिष्टतमं लोके तत्तत् प्राप्तोऽथ संशय ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नूनां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः व्यङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चनः व्यङ्कटेशसमो देवो न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीवेङ्कटगिरिमहात्म्ये श्रीवेङ्कटेशस्तोत्रं सम्पूर्णम्। हरि ओम्। व्यङ्कटेशो वासुदेव प्रद्युम्नोमितविक्रमः सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेव स्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महार्भक्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृद भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्द गोविन्द विष्णुर्वैकटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतिदं कीर्तितं यस्य विष्णोरमिततेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठेत् घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनलान् लभेत् रोगार्ते मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यद यदिष्टतमं लोके तत्तत् प्राप्तोऽथ संशय ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नूनां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः व्यङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चनः व्यङ्कटेशसमो देवो न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीवेङ्कटगिरिमहात्म्ये श्रीवेङ्कटेशस्तोत्रं सम्पूर्णम्। हरि ओम्।
व्यङ्कटेशो वासुदेव प्रद्म्युन्नोमितविक्रमः सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेव स्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महार्भत्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृद भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्द गोविन्द विष्णुर्वैकटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतिदं कीर्तितं यस्य विष्णोरमिततेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठेत् घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनलान् लभेत् रोगार्ते मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यदिष्टतमं लोके तत्तत्प्राप्तोऽत्र संशय ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नूनां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः व्यङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चनः व्यङ्कटेशसमो देवो न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीवेङ्कटगिरिमहात्म्ये श्रीवेङ्कटेशस्तोत्रं सम्पूर्णम्। हरि ओम्। व्यङ्कटेशो वासुदेव प्रद्म्युन्नोमितविक्रमः सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेव स्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महार्भत्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृद भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्द गोविन्द विष्णुर्वैकटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतिदं कीर्तितं यस्य विष्णोरमिततेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठेत् घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनलान् लभेत् रोगार्ते मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यदिष्टतमं लोके तत्तत्प्राप्तोऽत्र संशय ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नूनां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः व्यङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चनः व्यङ्कटेशसमो देवो न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीवेङ्कटगिरिमहात्म्ये श्रीवेङ्कटेशस्तोत्रं सम्पूर्णम्। हरि ओम्।
व्यङ्कटेशो वासुदेव प्रद्युम्नोऽमितविक्रमः सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेव स्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महार्भत्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृदभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्द गोविन्द विष्णुर्वैकटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तितं यस्य विष्णोरमिततेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठेत् घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनलान् लभेत् रोगार्ते मुच्यते रोगात् बद्धो मुच्यत बन्धनात् यद यदिष्टतमं लोके तत्तत् प्राप्तोऽथ संशय ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नूनां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः व्यङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चनः व्यङ्कटेशसमो देवो न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीवेङ्कटगिरिमहात्म्ये श्रीवेङ्कटेशस्तोत्रं सम्पूर्णम्। हरि ओम्। व्यङ्कटेशो वासुदेव प्रद्युम्नोऽमितविक्रमः सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेव स्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महार्भत्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृदभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्द गोविन्द विष्णुर्वैकटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तितं यस्य विष्णोरमिततेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठेत् घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनलान् लभेत् रोगार्ते मुच्यते रोगात् बद्धो मुच्यत बन्धनात् यद यदिष्टतमं लोके तत्तत् प्राप्तोऽथ संशय ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नूनां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः व्यङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चनः व्यङ्कटेशसमो देवो न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीवेङ्कटगिरिमहात्म्ये श्रीवेङ्कटेशस्तोत्रं सम्पूर्णम्। हरि ओम्।
व्यङ्कटेशो वासुदेव प्रद्युम्नोऽमितविक्रमः सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेव स्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महार्भत्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृदभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्द गोविन्द विष्णुर्वैकटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतिदं कीर्तितं यस्य विष्णोरमिततेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठेत् घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनलान् लभेत् रोगार्ते मुच्यते रोगात् बद्धो मुच्यत बन्धनात् यद यदिष्टतमं लोके तत्तत् प्राप्तोऽत संशय ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नूनां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः व्यङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चनः व्यङ्कटेशसमो देवो न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीवेङ्कटगिरिमहात्म्ये श्रीवेङ्कटेशस्तोत्रं सम्पूर्णम्। हरि ओम्। व्यङ्कटेशो वासुदेव प्रद्युम्नोऽमितविक्रमः सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेव स्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महार्भत्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृदभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्द गोविन्द विष्णुर्वैकटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतिदं कीर्तितं यस्य विष्णोरमिततेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठेत् घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनलान् लभेत् रोगार्ते मुच्यते रोगात् बद्धो मुच्यत बन्धनात् यद यदिष्टतमं लोके तत्तत् प्राप्तोऽत संशय ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नूनां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः व्यङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चनः व्यङ्कटेशसमो देवो न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीवेङ्कटगिरिमहात्म्ये श्रीवेङ्कटेशस्तोत्रं सम्पूर्णम्। हरि ओम्।
व्यङ्कटेशो वासुदेव प्रद्युम्नोऽमितविक्रमः सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महार्भत्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृद भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्द गोविन्द विष्णुर्वैकटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतिदं कीर्तितं यस्य विष्णोरमिततेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठेत् घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनलान् लभेत् रोगार्ते मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यद यदिष्टतमं लोके तत्तत् प्राप्तोऽत संशय ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नूनां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः व्यङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चनः व्यङ्कटेशसमो देवो न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीवेङ्कटगिरिमहात्म्ये श्रीवेङ्कटेशस्तोत्रं सम्पूर्णम्। हरि ओम्। व्यङ्कटेशो वासुदेव प्रद्युम्नोऽमितविक्रमः सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महार्भत्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृद भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्द गोविन्द विष्णुर्वैकटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतिदं कीर्तितं यस्य विष्णोरमिततेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठेत् घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनलान् लभेत् रोगार्ते मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यद यदिष्टतमं लोके तत्तत् प्राप्तोऽत संशय ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नूनां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः व्यङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चनः व्यङ्कटेशसमो देवो न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीवेङ्कटगिरिमहात्म्ये श्रीवेङ्कटेशस्तोत्रं सम्पूर्णम्। हरि ओम्।
व्यङ्कटेशो वासुदेव प्रद्युम्नोमितविक्रमः सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेव स्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महार्भत्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृद भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्द गोविन्द विष्णुर्वैकटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतिदं कीर्तितं यस्य विष्णोरमिततेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठेत् घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनलान् लभेत् रोगार्ते मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यद यदिष्टतमं लोके तत्तत् प्राप्तोऽत संशय ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नूनां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः व्यङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चनः व्यङ्कटेशसमो देवो न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीवेङ्कटगिरिमहात्म्ये श्रीवेङ्कटेशस्तोत्रं सम्पूर्णम्। हरि ओम्। व्यङ्कटेशो वासुदेव प्रद्युम्नोमितविक्रमः सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेव स्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महार्भत्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृद भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्द गोविन्द विष्णुर्वैकटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतिदं कीर्तितं यस्य विष्णोरमिततेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठेत् घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनलान् लभेत् रोगार्ते मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यद यदिष्टतमं लोके तत्तत् प्राप्तोऽत संशय ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नूनां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः व्यङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चनः व्यङ्कटेशसमो देवो न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीवेङ्कटगिरिमहात्म्ये श्रीवेङ्कटेशस्तोत्रं सम्पूर्णम्। हरि ओम्।
व्यङ्कटेशो वासुदेव प्रद्युम्नोमितविक्रमः सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेव स्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महार्भत्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृद भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्द गोविन्द विष्णुर्वैकटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतिदं कीर्तितं यस्य विष्णोरमिततेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठेत् घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनलान् लभेत् रोगार्ते मुच्यते रोगात् बद्धो मुच्यत बन्धनात् यदिष्टतमं लोके तत्तत्प्राप्तोऽत्र संशय ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नूनां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः व्यङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चनः व्यङ्कटेशसमो देवो न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीवेङ्कटगिरिमहात्म्ये श्रीवेङ्कटेशस्तोत्रं सम्पूर्णम्। हरि ओम्। व्यङ्कटेशो वासुदेव प्रद्युम्नोमितविक्रमः सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेव स्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महार्भत्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृद भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्द गोविन्द विष्णुर्वैकटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतिदं कीर्तितं यस्य विष्णोरमिततेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठेत् घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनलान् लभेत् रोगार्ते मुच्यते रोगात् बद्धो मुच्यत बन्धनात् यदिष्टतमं लोके तत्तत्प्राप्तोऽत्र संशय ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नूनां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः व्यङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चनः व्यङ्कटेशसमो देवो न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीवेङ्कटगिरिमहात्म्ये श्रीवेङ्कटेशस्तोत्रं सम्पूर्णम्। हरि ओम्।
व्यङ्कटेशो वासुदेव प्रद्युम्नोऽमितविक्रमः सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेव स्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महार्भत्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृदभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्द गोविन्द विष्णुर्वैकटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतिदं कीर्तितं यस्य विष्णोरमिततेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठेत् घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनलान् लभेत् रोगार्ते मुच्यते रोगात् बद्धो मुच्यत बन्धनात् यद यदिष्टतमं लोके तत्तत् प्राप्तोऽत्र संशय ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नूनां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः व्यङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चनः व्यङ्कटेशसमो देवो न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीवेङ्कटगिरिमहात्म्ये श्रीवेङ्कटेशस्तोत्रं सम्पूर्णम्। हरि ओम्। व्यङ्कटेशो वासुदेव प्रद्युम्नोऽमितविक्रमः सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेव स्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महार्भत्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृदभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्द गोविन्द विष्णुर्वैकटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतिदं कीर्तितं यस्य विष्णोरमिततेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठेत् घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनलान् लभेत् रोगार्ते मुच्यते रोगात् बद्धो मुच्यत बन्धनात् यद यदिष्टतमं लोके तत्तत् प्राप्तोऽत्र संशय ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नूनां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः व्यङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चनः व्यङ्कटेशसमो देवो न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीवेङ्कटगिरिमहात्म्ये श्रीवेङ्कटेशस्तोत्रं सम्पूर्णम्। हरि ओम्।
व्यङ्कटेशो वासुदेव प्रद्युम्नोमितविक्रमः सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपति कृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्ष सर्वदेव स्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महार्भत्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृदभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्द गोविन्द विष्णुर्वैकटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतिदं कीर्तितं यस्य विष्णोरमिततेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठेत् घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचनः अपुत्रो लभते पुत्रान् निर्धनो धनलान् लभेत् रोगार्ते मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यद यदिष्टतमं लोके तत्तत् प्राप्तोऽत्र संशय ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नूनां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः व्यङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चनः व्यङ्कटेशसमो देवो न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीवेङ्कटगिरिमहात्म्ये श्रीवेङ्कटेशस्तोत्रं सम्पूर्णम्।